आदिकाव्यं रामायणम्। अद्य वयं रामायणस्य विषये किञ्चित् अध्ययनं कुर्मः। आदिकाव्यम् इति सुप्रसिद्धं किमर्थं जातं, तथा च अस्य आदिकाव्यस्य यः लेखकः वर्तते सोऽपि आदिकवि इति ख्यातिं प्राप्तवान्। अनन्तरम् आदिकाव्यस्य आदिकविना यद् श्लोकं लिखितं तदपि आदिश्लोकः स्यात्। तर्हि उपलभ्यमानेषु काव्येषु सर्वादिमं महाकाव्यम् अयं रामायणं भवति। तदर्थम् आदिकाव्यम् इति सुप्रसिद्धम्। अनन्तरम् अस्य आदिकाव्यस्य रचयिता भवति वाल्मीकिमहर्षि। तदर्थं सः आदिकविः इति ख्यातिं प्राप्तवान्। रामायणकाव्यस्य आविर्भावः सम्बन्धं नाम अस्य आविर्भावः कथं जातं, का घटना आसीत्, तस्याः घटनायाः विषये किञ्चित् वयं ध्यानं दद्मः। यदा एकवारं वाल्मीकिमहर्षि स्वकीयेन शिष्येण सह नाम भारद्वाजेन सह तमसा नदीतीरं गतवान् आसीत्, तदा तत्र परितः विद्यमानं सुन्दरं वनप्रदेशं पश्यन् विहरति स्म। तस्मिन् समये एकः कस्यचित् वृक्षशाखायां क्रौञ्चपञ्चमिथुनं नाम स्त्री पुरुष क्रौञ्ची क्रौञ्चम् अतीव प्रेमानुरागेण वर्तमानं दृष्टवान्। क्रौञ्चपक्षी क्रौञ्चीपक्षिश्च उभौ अपि अनुरागं कुर्वतः स्नेहं कुर्वतः। तस्मिन्नेव समये क्रूरः कश्चन निषादः तयोः उभयोः अपि पक्षिणयोः मध्ये यः पुरुषपक्षी भवति तं पुरुषपक्षिं बाणेन हतवान्। तदानीं मृतं क्रौञ्चं दृष्ट्वा क्रौञ्ची बहु रोदितवती, व्याकुला आसीत्। तदा क्रौञ्चया वेदनां पश्यतः महर्षेः मनसि एकः महान् शोकः उत्पन्नः। तदानीं वाल्मीकिमहर्षेः मुखात् विना प्रयत्नेन कश्चन शब्दः श्लोकरूपेण तद् निर्गतः। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत् क्रौञ्चमिथुनादेकमवधि काममोहितम्। अयमेव श्लोकः आदिमश्लोकः भवति। अनन्तरम् अस्मिन् रामायणे सप्तकाण्डानि भवन्ति। बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, उत्तरकाण्डञ्च। हिंदी भाषायाम् उच्यते बालक अयोध्या से अरण्य गया, किसी सुंदर ने युद्ध का उत्तर दिया। अनेन प्रकारेण एतेषां सप्तकाण्डानां नामानि वयं स्मरणं कर्तुं शक्नुमः। एकैकस्मिन् काण्डे केचन सर्गाः सन्ति। अनन्तरं सम्पूर्णे रामायणे 45 नाम 45 अधिक 600 654 श्लोकाः सन्ति। अस्य रामायणस्य वैशिष्ट्यं वर्तते नाम अपरं नाम भवति 24 गायत्रीमन्त्रे 24 वर्णाः भवन्ति। तेषु एकमपि वर्णं स्वीकृत्य नाम एकम् एकं यदि वर्णं स्वीकुर्मः चेत् प्रत्येकस्य वर्णस्य कृते 1000 नाम सहस्रे श्लोकं तैः लिखितं। प्रथमश्लोकस्य आदौ कविः प्रयुक्तवान् इत्यतः रामायणे 24 श्लोकाः सन्ति।
अनन्तरं श्रीरामचन्द्रः त्रेताद्वापरयुगयोः सन्धिकाले आसीत् इति परिशीलनेन ज्ञायते। किं ज्ञायते नाम विक्रमशकस्य प्रायः 200 अधिक 500 वर्षेभ्यः पूर्वमेव रामायणस्य रचना एतैः कृता इति। रामायणे रामस्य चरित्रं यदस्ति तद् बहु सुललित वर्तते। रामायणं सदाचारस्य सद्गुणानां नाम भारतीयसंस्कृतिसभ्यता कृते आधारभूतः ग्रन्थविशेषः भवति। अत्र किं दर्शितमस्ति नाम दशरथस्य कृते रामस्य पितृभक्तिः कथमासीत्। रामादिषु राम लक्ष्मण भरत शत्रुघ्न चतुर्षु भ्रातृषु दशरथस्य पुत्रवात्सल्यं कथमासीत्। अद्यत्वे वयं पश्यामः चेत् यः ज्येष्ठः किमपि करोति तस्य कृते पिता अपि सम्यक् सर्वं ददाति, कनिष्ठः किमपि न करोति चेत् तस्य उपरि ध्यानं किञ्चित् ददाति। परञ्च तादृशी स्थितिः दशरथः न कृतवान्। दशरथः रामलक्ष्मणभरतशत्रुघ्नषु चतुर्षु अपि पुत्रेषु सम्यक्तया ध्यानं पुत्रवात्सल्यं कृतवान्। हनुमानस्य रामं प्रति स्वामिभक्तिः कथमासीत्। अनन्तरं रामः प्रजासु कथं वात्सल्यं दत्तवान्। लक्ष्मणभरतशत्रुघ्नषु रामस्य अव्याजः भ्रातृस्नेहः कथमासीत् इति सर्वं रामायणे यदि वयं पश्यामः चेत् तत्र मिलति। रामो विग्रहवान् धर्मः, रामः सत्यपराक्रमः। यदि वयं धर्मस्य विषये वदामः, धर्मनदूसर सत्यसमाना आगमनिगमपुराणबखाना। स सत्यपराक्रमी आसीत्, सत्य अटली आसीत्, नाम सत्य दृढः। यद् अस्ति सत्यं तदेव सः करोति, उचितं मार्गमेव चयनं करोति स्म। धर्मस्य सत्यस्य च मूर्तिवान् साक्षात् रामः आसीत्। धर्मस्य उपरि धर्मस्य एव विजयः भवति इति अस्माभिः ज्ञायते। तथापि सुखसमृद्धिः ऐश्वर्येण च विलसितं धर्मप्रधानं रामराज्यम् इति अस्माभिः ज्ञातमेव। नाम उक्तमस्ति यश्च रामं न पश्येत्तु यं च रामो न पश्यति निन्दितस्म जनो लोके स्वात्माप्येनं विगर्हते। नाम रामराज्ये यदि रामः स्वकीयां प्रजां न पश्यति चेत् स्व आत्मनि दुःखितः भवति स्म। एवं रामं जनाः न पश्यन्ति स्म केनापि कारणेन चेत् ते जनाः दुःखम् अनुभवन्ति स्म, पाश्चात्यं कुर्वन्ति स्म। नाम अस्मिन् दिने मया राम किमर्थं न दृष्टः। अत्र सूर्यवंशचक्रवर्तीनां दिलीपरघुदशरथादीनाम् एतेषां सर्वेषां चरित्रं वर्णितमस्ति। तेषु सर्वेषु अस्य श्रीरामस्य चरित्रं सम्यक्तया वर्णितमस्ति वाल्मीकिद्वारा। अनेन प्रकारेण रामायणम् आधारीकृत्य बहवः ग्रन्थाः अपि सन्ति, नाटकानि सन्ति, काव्यानि सन्ति। तथा आदर्शधार्मिकजीवनमूल्यैः विभूषितं रामायणम् आधारीकृत्य किञ्चित् कथापरिवर्तेन रचनाः रामायणकृताः अन्येपि केचन दृश्यन्ते। नाम रामायणं स्वीकृत्य अस्माकं संस्कृतवाङ्मयस्य ये पण्डिताः सन्ति तैः बहु किमपि लिखितं रामायणम् आधारीकृत्य। अध्यात्मरामायणम्, आनन्दरामायणं, चम्पूरामायणम्, उत्तररामचरितम् इति बहु किमपि अस्ति। तर्हि रामायणम् आधारीकृत्य तैः इति सर्वं सम्यक्तया लिखितम्।
अत्र मुख्यतया वयं पश्यामः चेत् किं भवति, अस्य रामायणस्य नाम सारविशेषः वदन्नस्मि। अस्य रामायणस्य अपरं नाम अस्ति चतुर्विंशतिसाहस्री इति संहिता। अस्य रचना कदा जाता चेत् 200+ पूर्वमेव अस्य रामायणस्य रचना अभवत्, विक्रमशकस्य प्रायः। अत्र रामायणग्रन्थाः सन्ति, अध्यात्मरामायणम्, अद्भुतरामायणम्, आनन्दरामायणम् इति। अस्मिन् रामायणे 7 काण्डानि सन्ति। तेषु 7 काण्डेषु 645 नाम 45+600 सर्गाः सन्ति। तेषु 24,000 श्लोकाः सन्ति। अनन्तरं संस्कृतवाङ्मये आदिकविः कः, आदिकाव्यं किम्, आदिश्लोकं किं चेत्, यः आदिकविः भवति सः वाल्मीकि। वाल्मीकिना किं रचितं, रामायणं। रामायणं यद् रचितं तस्य आदिमं श्लोकं किं भवति, आदिश्लोकं। चेत् आदिकविः कः, आदिकाव्यं किम्, आदिश्लोकं किं चेत् अस्माभिः रामायणम् अवश्यमेव स्मर्तव्यं। 7 काण्डानि कानि सन्ति चेत् पुनः वदामि। बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, अनन्तरम् उत्तरकाण्डम्। अस्य रामायणस्य अस्माभिः किञ्चित् अवश्यमेव जागरूकतया किम् अस्ति, अस्मिन् रामायणे काः काः घटनाः सन्ति, तासां सर्वासामपि घटनानाम् अस्माभिः परिशीलनं कर्तव्यं, द्रष्टव्यम्, अनञ्च व्यवहारेपि आननीयं भवतु इति अस्य आदिकाव्यरामायणस्य सारभूतः वृत्तान्तः भवति। अनन्तरम् इतोपि आगामिकाले तत्तत् काव्यस्य, तत्तत् नाटकस्य संक्षिप्तरूपेण नाम लघुसमयेन, किञ्चित् समयेन, न्यूनसमयेन वृत्तान्तविशेषं तस्य अहम् उद्धरीकरोमि। धन्यवादः।